क्रूरं पवदेवागोजः प्रभोजो मयि प्राणापानौ जन्मे चित्रं चक्षुषोरिदयस्य मनसो वाकितृणं बृहस्पतिर्वेददधातु तन्नो भवतु वनस्पति ॐ भूर्भुवस्सुवः तयानन्द्रा भुवधूति सदा व्रतः सकामया सचितया व्रता तथा सत्यो मदानामघोषितो अदशनन्द दृढाजिलारुजेवसु अभिगुणः सखीनाम् अभिगादरिद्र्याणं सतं भवाशोदेः कया त्वन्नव्याभिमानसेव्यधन्न कया चोद्रभृहावरम् इन्द्रो विश्वस्य राजति सन्नो असुदिवति सञ्चतुष्वति सन्नो मित्रः शम्वरुणः सन्नो भवदहमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरमः सन्नो वारभवताहुं सन्नतभवसूर्यः सन्नः कलिकतदेवः वदन्यो अभिवर्धतु आनिशं भवन्तु नः सर्वं रात्रिः प्रतिदीयताम् सन्न इन्द्राग्नि भवतामहोभिः सन्न इन्द्र वरुणारारभ्य सन्न इन्द्रा भूगणा वाजसातु समिन्द्रा सोमा सुहिताय संयोः तन्नो देवीरभिषया आपो भवन्तु पीतरि संयोरभिषमन्तु नः शोणार्वतभिनो भवार्चनादिभिषहि यजानः सर्वसमृताः आपोहिषामयो भुवतानहो द्विगदाननः महेरणाय शशि यो वः शिवनमो रसतस्य भाजयते हनः उषति दिवमादरः तस्मारङ्गमामहो यशस्याहिलिङ्गवत् आपो जनयता जनः यो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्मशान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि कृतेन्द्रगुं हमामितस्य मायशुषा सर्वाणि भूतानि समीक्षन्तां मित्रशाहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रसे चक्षुषा समीक्षामहि कृतेन्द्रगुं हमाज्योते सन्नयिज्या सन्ज्योति सन्नयिज्या नमस्ते हरज्योतिः नमस्ते अस्वसिते अन्यासे अस्मद्बन्धुहिताय पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते तनयिन्यवे नमस्ते